श्रीमद्वाग्भट विरचितम् अष्टाङ्गहृदयं सूत्रस्थानम् आयुष्काम्यम् अध्यायः। श्लोकः। रजस्समस्य मनसो दोष्य दोषावधारितौ सन्धिः रजः प्लस तमः विसर्गसन्धिः तमः प्लस च विसर्गसन्धिः मनसः प्लस दो विसर्गसन्धिः दोषौ प्लस उधारितौ अयवयावसन्धिः अन्तर्लिङ्गविभक्तिवचनानि। रजः सकारान्तनपुंसकलिङ्गं प्रथमा एकवचनं तमः सकारान्तनपुंसकलिङ्गं प्रथमा एकवचनं च अव्यय मनसः सकारान्तनपुंसकलिङ्गं षष्ठी एकवचनं द्वौ अकारान्तपुल्लिङ्गं प्रथमा एकवचनं दोषौ अकारान्तपुल्लिङ्गं प्रथमा द्विवचनम् उदाहृतौ अकारान्तपुल्लिङ्गं प्रथमा द्विवचनं विशेषण विशेष्य द्वौ विशेषणं दोषौ विशेष्य पदार्थः रजः रजस तमः तमस च एंड मनसः ऑफ द माइंड द्वौ टू च एंड दोषौ टू दोषास उदाहृतौ कोटेड ब्रॉट अप अन्वयः मनसः रजः तमः च इति द्वौ दोषौ उदाहृतौ स्तः। अर्थः देयर आर टू दोषास ऑफ द माइंड brought up as rajas and tamas। धन्यवादः।